स्वच्छाकेसरिणः स्वच्छः स्वच्छायायासितेन्दवः त्राजन्तां वो मधुरिपः प्रपन्नाब्धिच्छिदो नखाः अपूर्वं यद्वस्तु प्रथयति विना कारणकलां जगद्ग्राहप्रख्यं निजरसभरात् सारयति च क्रमात् प्रख्योपाख्या प्रसरसुभगं भासयति तत्सरस्वत्यास्तत्त्वं कविसहृदयाख्यं विजयते यदुन्मीलनशक्त्यैव विश्वमुन्मीलति क्षणात् स्वात्मायतनविश्रान्तां तां वन्दे प्रतिभां शिवाम् या स्मर्यमाणा श्रेयांसि सूते ध्वंसयते रुजः ताम् अभीष्टफलोदारकल्पवल्लीं स्तुवे शिवाम्। एवं अविवक्षितवाच्य विवक्षितान्यवरवाच्य भेदेन ध्वनिर्द्विप्रकारः प्रकाशितः। तत्र अविवक्षितवाच्यस्य प्रभेद प्रतिपादनाय इदमुच्यते। अर्थान्तरे संक्रमितमत्यन्तं वा तिरस्कृतम् अविवक्षितवाच्यस्य ध्वनेर्वाच्यं द्विधा मतम् तथा विधाभ्यां च ताभ्यां व्यङ्ग्यस्यैव विशेषः। तत्र अर्थान्तरसंक्रमितवाच्यो यथा स्निग्धश्यामलकान्तिलिप्तवियतः वेल्लद्बलाकाघनाः वाताशीकरिणः पयोदसुहृदाम् आनन्दकेकाः कलाः कामं सन्तो दृढं कठोरहृदयो रामोऽस्मि सर्वं सहे वैदेही तो कथं भविष्यति हा हा देवी धीरा भव इत्यत्र रामशब्दः। अनेन हि व्यङ्ग्यधर्मान्तरपरिणतः संज्ञी प्रत्याय्यते न संज्ञिमात्रम्। यथा च ममैव विषमबाणलीलायां कालाजा अन्तिगुणा जालादे सहीहिं भेप्पन्ति रैकिरणानुग्रह्यायि होन्ति कमलायि कमलायि तदा जायन्ते गुणा यदा ते सहृदयैर्गृह्यन्ते रविकिरणानुगृहीतानि भवन्ति कमलानि कमलानि इत्यत्र द्वितीयः कमलशब्दः। अत्यन्ततिरस्कृतवाच्यो यथा आदिकवेर्वाल्मीकेः रविसङ्क्रान्तसौभाग्यः तुषारावृतमण्डलः निश्वासान्ध इवादर्शः चन्द्रमा न प्रकाशते इति। अत्र अन्धशब्दः। गणं च मत्तमेहं धारालुळियज्जुणायि अवणायि निरहङ्कारमियङ्काहरन्ति नीलावो निसावो गगनं च मत्तमेघं धारालुलितार्जुनानि च वनानि निरहङ्कारमृगाङ्काहरन्ति नीला अपि निशाः। अत्र मत्त निरहंकार शब्दौ असंलक्ष्य क्रमोद्योतः क्रमेण द्योतितः परः विवक्षिताभिधेयस्य ध्वनेरात्मा द्विधामतः। मुख्यतया प्रकाशमानः व्यङ्ग्यः अर्थः ध्वनेरात्मा। स च वाच्यार्थापेक्षया
कश्चित् अलक्ष्यक्रमतया प्रकाशते, कश्चित् क्रमेण इति द्विधा मतः। तत्र रसभाव तदाभास तत्प्रशान्त्यादिरक्रमः ध्वनेरात्माङ्गिभावेन भासमानो व्यवस्थितः। रसादिरर्थः हि सहैव वाच्येन अवभासते। रसादिरर्थो हि सह इव वाच्येन अवभासते। स च अंगित्वेन अवभासमानो ध्वनेरात्मा। इदानीं रसवदलङ्कारात् अलक्ष्यक्रमद्योतनात्मनो ध्वनेः विभक्तो विषयः इति प्रदर्श्यते। वाच्यवाचकचारुत्वहेतूनां विविधात्मनां रसादिपरता यत्र सध्वनेर्विषयो मतः। रसभाव तदाभास तत्प्रशमलक्षणं मुख्यमर्थमनुवर्तमाना यत्र शब्दार्थालङ्कारा गुणाश्च परस्परं ध्वन्यपेक्षया विभिन्नरूपा व्यवस्थिताः तत्र काव्ये ध्वनिरिति व्यपदेशः। रस भाव तदाभास तत्प्रशमलक्षणं मुख्यमर्थमनुवर्तमानाः यत्र शब्दार्थालङ्कारा गुणाश्च परस्परं ध्वन्यपेक्षया विभिन्नरूपाः व्यवस्थिताः तत्र काव्ये ध्वनिरिति व्यपदेशः। प्रधाने अन्यत्र वाक्यार्थे यत्राङ्गं तु रसादयः काव्ये तस्मिन् अलङ्कारो रसादिरिति मे मतिः। यद्यपि रसवदलङ्कारस्य अन्यैर्दर्शितो विषयः तथापि यस्मिन् काव्ये प्रधानतया अन्यः अर्थः वाक्यार्थीभूतः तस्य च अंगभूता ये रसादयः ते रसादेरलङ्कारस्य विषयाः इति मामकीनः पक्षः। तद्यथा चाटुषु त्रयोलङ्कारस्य वाक्यार्थत्वेपि रसादयः अंगभूता दृश्यन्ते। स च रसादिः अलङ्कारः शुद्धः संकीर्णो वा तत्राद्यो यथा किं हास्येन न मे प्रयास्यसि पुनः प्राप्तश्चिराद्दर्शनं हेयं निष्करुणा प्रवासरुचिता हेनासि दूरीकृतः स्वप्नं तेष्विति ते वदन् प्रियतमं व्यासक्तकण्ठग्रहो बुद्ध्वा रोदिति रिक्तबाहुवलयः तारं रिपुस्त्रीजनः इत्यत्र करुणरसस्य शुद्धस्य अंगभावात् स्पष्टमेव रसवदलङ्कारत्वम् एवं विधे विषये रसान्तराणां स्पष्ट एव अंगभावः। संकीर्णो रसादिः अंगभूतो यथा क्षिप्तो हस्तावलग्नः प्रसभमभिहतोऽपि आददानोंशुकान्तं गृह्णन् केशेषु अपास्तः चरणं पतितो नेक्षितः संभ्रमेण आलिंगन यो वधूतः त्रिपुरयुवतिभिः साश्रुनेत्रोत्पलाभिः कामीव आर्द्रापराधः सदहतु दुहितं शाम्भवो वशरग्निः इत्यत्र त्रिपुररिपु प्रभावातिशयस्य वाक्यार्थत्वे ईर्ष्या विप्रलम्भस्य श्लेषसहितस्य अंगभावः इति
एवं विध एव रसवदाद्यलङ्कारस्य न्याय्यो विषयः। अतएव च ईर्ष्याभिप्रलम्भकरुणयोः अङ्गत्वेन व्यवस्थानात् समावेशो न दोषः। यत्र हि रसस्य वाक्यार्थी भावः तत्र कथम् अलङ्कारत्वम्। अलङ्कारो हि चारुत्वहेतुः प्रसिद्धः, न त्वसौ आत्मैव आत्मनः चारुत्वहेतुः। तथा च अयमत्र संक्षेपः। रसभावादितात्पर्यमाश्रित्य विनिवेशनम् अलङ्कृतीनां सर्वासाम् अलङ्कारत्वसाधनम्। तस्माद् यत्र रसादयो वाक्यार्थीभूताः स सर्वो न रसादेरलङ्कारस्य विषयः, स ध्वनेः प्रभेदः। तस्य उपमादयः अलङ्काराः। यत्र तु प्राधान्येन अर्थान्तरस्य वाक्यार्थी भावे रसादिभिः चारुत्वनिष्पत्तिः क्रियते, सः रसादेः अलङ्कारतायाः विषयः। एवं ध्वनेः उपमादीनां रसवदलङ्कारस्य च विभक्तविषयता भवति। यदि तु चेतनानां वाक्यार्थी भावो रसाद्यलङ्कारस्य विषयः इत्युच्यते, तर्हि उपमादीनां प्रविरलविषयता निर्विषयता वा अभिहिता स्यात्। यस्मात् अचेतनवस्तुवृत्ते वाक्यार्थी भूते पुनः चेतनवस्तुवृत्तान्तयोजनया यथा कथञ्चित् भवितव्यम्। अथ सत्यामपि तस्यां यत्र अचेतनानां वाक्यार्थी भावः नासौ रसवदलङ्कारस्य विषयः इत्युच्यते, तत् महतः काव्यप्रबन्धस्य रसनिधानभूतस्य नीरसत्वम् अभिहितं स्यात्। यथा तरङ्गभ्रूभङ्गक्षुभितविहगश्रेणिरसना विकर्षन्ति क्षेमं वसनमिव संरम्भशिथिलम्। यथा विद्धं याति स्खलितमभिसन्धाय बहुशः नदीरूपेण इयं ध्रुवम् असहना सा परिणता। यथा वा तन्वी मेघजलार्द्रपल्लवतया धौताधरे वाश्रुभिः शून्येव आभरणैः स्वकालविरहात् विश्रान्तपुष्पोद्गमा चिन्ता मौनमिवाश्रिता मधुकृतां शब्दैर्विना लक्ष्यते मधुलिहां शब्दैर्विना लक्ष्यते चण्डी मामवधूय पादपतितं जातानुतापे वसा। यथा वा तेषां गोपवधूविलाससुहृदां राधारहस्साक्षिणां क्षेमं भद्र कलिन्दशैलतनयातीरे लतावेश्मनां विच्छिन्ने स्मरतल्पकल्पनमृदुच्छेदोपयोगे अधुना ते जाने जरठी भवन्ति गलन्नीलत्विषः पल्लवाः। इत्येवमादौ विषये अचेतनानां वाक्यार्थी भावेपि चेतनवस्तुवृत्तान्तयोजना अस्त्येव। अथ यत्र चेतनवस्तुवृत्तान्तयोजना अस्ति तत्र रसादिरलङ्कारः। तत् एवं सति उपमादयो निर्विषयाः प्रविरलविषयाः वा स्युः। यस्मात् नास्त्येवासौ अचेतनवस्तुवृत्तान्तो यत्र चेतनवस्तुवृत्तान्तयोजना नास्ति
अन्ततो विभावत्वेन तस्मात् अङ्गत्वेन च रसादीनाम् अलङ्कारता यः पुनरङ्गी रसो भावो वा सर्वाकारम् अलङ्कार्यः सध्वनेरात्मा इति। किञ्च तमर्थमवलम्बन्ते येऽङ्गिनं ते गुणा स्मृताः अङ्गाश्रितास्त्वलङ्कारामन्तव्याः कटकादिवत्। ये तमर्थं रसादिलक्षणम् अङ्गिनं सन्तम् अवलम्बन्ते ते गुणाः चौर्यादिवत्। वाच्यवाचकलक्षणानि अङ्गानि ये पुनः तदाश्रिताः ते अलङ्कारामन्तव्याः कटकादिवत्। तथा च शृङ्गार एव मधुरः परः प्रह्लादनो रसः तन्मयं काव्यमाश्रित्य माधुर्यं प्रतितिष्ठति। शृंगार एव रसान्तरापेक्षया मधुरः प्रह्लादहेतुत्वात् तत्प्रकाशनपरशब्दार्थतया काव्यस्य स माधुर्यलक्षणो गुणः। श्रव्यत्वं पुनः ओजसोऽपि साधारणम् इति। शृङ्गारे विप्रलम्भाख्ये करुणे च प्रकर्षवत् माधुर्यम् आर्द्रतां याति यतस्तत्राधिकं मनः। शृङ्गारे विप्रलम्भाख्ये करुणे च प्रकर्षवत् माधुर्यम् आर्द्रतां याति यतस्तत्राधिकं मनः। विप्रलम्भ शृंगार करुणयोस्तु माधुर्यमेव प्रकर्षवत् सहृदय हृदय आवर्जन अतिशय निमित्तत्वात्। रौद्रादयो रसा दीप्त्या लक्ष्यन्ते काव्यवर्तिनः तद्व्यक्तिहेतु शब्दार्थावाश्रित्य व्यवस्थितम्। रौद्रादयो हि रसाः परां दीप्तिम् उज्ज्वलतां जनयन्ति इति लक्षणया एव दीप्तिः इत्युच्यन्ते। दीप्तिरित्युच्यते। तत्प्रकाशनपरशब्दः दीर्घसमासरचनालङ्कृतं वाक्यं यथा चञ्चद्भुतभ्रमितचण्डगदाभिघातसञ्चूर्णितो रुजुगलस्य सुयोधनस्य स्त्यानवदद्धघनशोणितशोणपाणिः उत्तं सगिष्यति कचान् तव देवि भीमः। तत्प्रकाशनपरश्चार्थः अनपेक्षितदीर्घसमासरचनः प्रसन्नवाचकाभिधेयः यथा यो यः शस्त्रं बिभर्ति स्वभुजगुरुमद पाण्डवीनां चमूनां यो यः पाञ्चालगोत्रे शिशुः अधिकवया गर्भशय्यां गतो वा यो यस्तत्कर्मसाक्षी चरति मयिरणे यश्च यश्च प्रतीपः क्रोधान्धस्य तस्य स्वयमपि जगताम् अन्तकस्यान्तकोऽहम्। इत्यादौ द्वयोः ओजस्त्वं समर्पकत्वं काव्यस्य यत्तु सर्वरसान् प्रति स प्रसादो गुणोऽज्ञेयः सर्वसाधारणप्रियः। प्रसादस्तु स्वच्छता शब्दार्थयोः स च सर्वरससाधारणो गुणः सर्वरचनासाधारणश्च व्यङ्ग्यार्थापेक्षया एव मुख्यतया व्यवस्थितो मन्तव्यः।
श्रुतिदुष्टादयो दोषा अनित्या ये च दर्शिताः ध्वन्यात्मन्येव शृङ्गारे ते हेया इत्युदाहृताः। अनित्यादोषाश्च ये श्रुतिदुष्टादयः सूचिताः तेऽपि न वाच्ये अर्थमात्रे न च व्यङ्ग्ये शृङ्गारव्यतिरेकिणी शृङ्गारे वा ध्वनेरात्मभूते। किं तर्हि ध्वन्यात्मनि एव शृङ्गारे अङ्गितया व्यङ्ग्ये ते हेयाः इत्युदाहृताः। अन्यथा हि तेषाम् अनित्यदोषतैव न स्यात्। एवम् अयम् असंलक्ष्यक्रमद्योतो ध्वनेरात्मा प्रदर्शितः सामान्येन तस्याङ्गानां प्रभेदा ये प्रभेदा स्वगताश्च ये तेषाम् आनन्त्यम् अन्योन्यसम्बन्धपरिकल्पने। अंगितया व्यङ्ग्यः रसादिः विवक्षितान्यपरवाच्यस्य ध्वनेः एक आत्माय उक्तः तस्य अंगानां वाच्यवाचकानुपातिनाम् अलङ्काराणां ये प्रभेदाः निरवधयः ये च स्वगताः तस्य अंगिनोऽर्थस्य रसभावतदाभास तत्प्रशमलक्षणाः विभाव अनुभाव व्यभिचारि प्रतिपादन सहिता अनन्ताः स्वाश्रयापेक्षया निस्सीमानः विशेषाः तेषाम् अन्योन्यसम्बन्धपरिकल्पने क्रियमाणे कस्यचित् अन्यतमस्यापि रसस्य प्रकाराः परिसङ्ख्यातुं न शक्यन्ते किमुत सर्वेषाम्। तथा हि शृङ्गारस्य अंगिनः तावत् आद्यौ द्वौ भेदौ संभोगः विप्रलम्भश्च। संभोगस्य च परस्पर प्रेम दर्शन सुरत विहरणादि लक्षणाः प्रकाराः विप्रलम्भस्यापि अभिलाषेर्ष्या विरह प्रवास विप्रलम्भादयः तेषां च प्रत्येकं विभावानुभाव व्यभिचारि भेदाः तेषां च देशकालाद्याश्रयावस्था भेदः इति स्वगत भेदापेक्षया एकस्य तस्य अपरिमेयत्वं। किं पुनः अंगप्रभेदकल्पनायां ते हि अंगप्रभेदाः प्रत्येकम् अंगिप्रभेदसम्बन्धपरिकल्पने क्रियमाणे सति आनन्त्यमेव उपयान्ति। दिङ्मात्रं तूच्यते येन व्युत्पन्नानां सचेतसां बुद्धिरासादिता लोका सर्वत्रैव भविष्यति। दिङ्मात्र कथनेन हि व्युत्पन्नानां सहृदयानाम् एकत्रापि रसभेदे सह अलङ्कारैः अंगाङ्गिभावपरिज्ञानात् आसादित आलोका बुद्धिः सर्वत्रैव भविष्यति। तत्र शृङ्गारस्याङ्गिनो यत्नादेकरूपानुबन्धवान् सर्वेष्वेव प्रभेदेषु नानुप्रासः प्रकाशकः। अंगिनो हि रसस्य अंगिनो हि शृङ्गारस्य ये उक्ताः प्रभेदाः तेषु सर्वेषु एकप्रकारानुबन्धितया प्रबन्धेन प्रवृत्तः अनुप्रासः न व्यञ्जकः। अंगिनः इत्यनेन अंगभूतस्य शृङ्गारस्य एकरूपानुबन्धनुप्रासनिबन्धने कामचारमाः। ध्वन्यात्मभूते शृङ्गारे यमकादिनिबन्धनम् शक्तावपि प्रमादित्वं विप्रलम्भे विशेषतः। ध्वनेरात्मभूतशृङ्गारः तात्पर्येण वाच्यवाचकाभ्यां प्रकाश्यमानः तस्मिन् यमकादीनां यमकप्रकाराणां निबन्धनं
दुष्कर शब्दभंग श्लेषादीनां शक्तावपि प्रमादित्वम् प्रमादित्वम् इत्यनेन एतत् दर्श्यते काकतालीयेन कदाचित् कस्यचित् एकस्य यमकादेः निष्पत्तावपि धूम्ना अलङ्कारान्तरवत् रसाङ्गत्वेन निबन्धः न कर्तव्यः इति विप्रलम्भे विशेषतः इत्यनेन विप्रलम्भे सौकुमारी अतिशयः ख्याप्यते तस्मिन् द्योत्ये यमकादेः अङ्गस्य निबन्धः नियमात् न कर्तव्यः इति अत्र युक्तिः अभिधीयते रस आक्षिप्ततया यस्य बन्धः शक्यक्रियो भवेत् अपृथग्यत्मनिर्वर्त्य सोऽलङ्कारो ध्वनौ मतः अपृथग्यत्मनिर्वर्त्यः തെറ്റുണ്ട് सोऽलङ्कारो ध्वनौ मतः निष्पत्ताव आश्चर्यभूतोऽपि यस्यालङ्कारस्य रसाक्षिप्ततया एव बन्धः शक्यक्रियो भवेत् सः अस्मिन् अलक्ष्यक्रमव्यङ्ग्ये ध्वनौ अलङ्कारो मतः तस्यैव रसाङ्गत्वं मुख्यम् इत्यर्थः यथा कपोले पत्राली करतल निरोधेन मृदिता निपीतो निश्वासैः अयम् अमृतहृद्यो धररसः मुहुः कंठे लग्नस्तरलयति बाष्पस्तनतटीं प्रियो मन्युर्जातः तव निरनुरोधे न तु वयम् रसाङ्गत्वे च तस्य लक्षणम् अपृथग्यत्न निर्वर्त्यत्वम् इति यो रसं बन्धुमध्यवसितस्य कवेः अलङ्कारः तान् वासनामत्यूह्य यत्नान्तरमास्थितस्य निष्पद्यते सः न रसाङ्गम् इति यमके च प्रबन्धेन बुद्धिपूर्वकं क्रियमाणे नियमेनैव यत्नान्तरपरिग्रहः आपतति शब्दविशेष अन्वेषण रूपः अलङ्कारान्तरेष्वपि तत्तुल्यमिति चेत् नैवम् अलङ्कारान्तराणि हि निरूप्यमाण दुर्घटनान्यपि रससमाहितचेतसः प्रतिभानवतः कवेः अहं पूर्विकया परापतन्ति यथा कादम्बरी दर्शनावसरे यथा च मायाराम शिरोदर्शनेन विह्वलायां सीतादेव्यां सेतौ युक्तं चैतत् यतः रसाः वाच्यविशेषैः एव आक्षेप्तव्याः तत्प्रतिपादकैः शब्दैः तत्प्रकाशिनो वाच्यविशेषा एव रूपकादयः अलङ्काराः तस्मात् न तेषां बहिरङ्गत्वं रसाभिव्यक्तौ यमकदुष्करमार्गेषु तु तत् स्थितमेव यत्तु रसवन्ती कानिचिद् यमकादीनि दृश्यन्ते तत्र रसादीनाम् अङ्गता यमकादीनां तु अङ्गितैव रसाभासे च अङ्गत्वमपि अविरुद्धम् अङ्गितया तु व्यङ्ग्ये रसे नाङ्गत्वं पृथक् प्रयत्ननिर्वर्त्यत्वात् यमकादेः अस्यैवार्थस्य संग्रहश्लोकाः रसवन्ति वस्तूनि सालङ्काराणि कानिचित् एकेनैव प्रयत्नेन निर्वर्त्यन्ते महाकवेः यमकादिनिबन्धे तु पृथग्यत्नोऽस्य जायते शक्तस्यापि रसेऽङ्गत्वं तस्मादेषां न विद्यते रसाभासाङ्गभावस्तु यमकादेर्न वार्यते ध्वन्यात्मभूते शृङ्गारे त्वङ्गता नोपपद्यते इदानीं ध्वन्यात्मभूतस्य शृङ्गारस्य व्यञ्जकः अलङ्कारवर्गः आख्यायते ध्वन्यात्मभूते शृङ्गारे समीक्ष्य विनिवेशितः
रूपकादिरलङ्कारवर्ग एति यथार्थताम्। अलङ्कारो हि बाह्य अलङ्कारसाम्यात् अंगिनः चारुत्वहेतुः उच्यते। वाच्यालङ्कारवर्गश्च रूपकादिः यावानुक्तः वक्ष्यते च कैश्चित् अलङ्काराणाम् अनन्तत्वात् स सर्वोऽपि यदि समीक्ष्य विनिवेश्यते तत् अलक्ष्यक्रमव्यङ्ग्यस्य ध्वनेः अंगिनः सर्वस्यैव चारुत्वहेतुर्निष्पद्यते। एषा चास्य विनिवेशने समीक्षा। विवक्षा तत्परत्वेन नाङ्गित्वेन कदाचन। काले च ग्रहणत्यागौ नातिनिर्वहणैषिता। निर्व्यूढावपि चाङ्गत्वे यत्नेन प्रत्यवेक्षणम्। रूपकादेरलङ्कारवर्गस्याङ्गत्वसाधनम्। रसबन्धेषु अत्यादतमनाः कविः यमलङ्कारं तदङ्गतया विवक्षति। यथा कलापाङ्गां वृष्टिं स्पृशसि बहुशो वेपथुमतीं। रहस्याख्यायी वस्वनसि मृदुकर्णन्तिकचरः। करो व्याधुन्वत्याः पिबसि रति सर्वस्वमधुरम्। वयं तत्त्वान्वेषान्मधुकरा हतास्त्वं खलु कृती। अत्र हि भ्रमरस्वभावोक्तिः अलङ्कारः रसानुगुणः। नाङ्गित्वेन इति न प्राधान्येन। कदाचित् रसादितात्पर्येण विवक्षितोऽपि हि अलङ्कारः कश्चित् अंगित्वेन विवक्षितो दृश्यते। यथा चक्राभिघातप्रसभाज्ञयैव चकारयो राहुवधूजनस्य आलिङ्गनोद्दामविलासवन्ध्यं रथोत्सवं चुम्बनमात्रशेषम्। अत्र हि पर्यायोक्तस्य अंगित्वेन विवक्षा। रसादितात्पर्ये सत्यभि इति। अंगत्वेन विवक्षितमपि यम् अवसरे गृह्णाति नानवसरे। अवसरे गृहीति यथा उद्दामुत्कलिकां विपाण्डुररुचं प्रारब्धजृम्भं क्षणात् आयासं श्वसनोद्गमैः अविरलैरातन्वतीमात्मनः अद्य उद्यानलतामिमां समदनां नारीमिवान्यां ध्रुवं पश्यन् कोपविपाटलद्युति मुखं देव्याः करिष्याम्यहम्। इत्यत्र उपमा श्लेषस्य। गृहीतमपि च यमवसरे त्यजति इत्यत्र उपमाश्लेषस्य। गृहीतमपि च यम् अवसरे त्यजति तद् रसानुगुणतया अलङ्कारान्तरापेक्षया। यथा रक्तस्त्वं नवपल्लवैः अहमपि श्लाघ्यैः प्रियाया गुणैः त्वामायान्ति शिलीमुखाः स्मरधनुर्मुक्तास्तथा मामपि कान्ताः पादतलाहतिः तव मुदे तद्वन्ममापि आवयोः सर्वं तुल्यम् अशोक केवलमहं धात्रा सशोकः कृतः। अत्र हि प्रबन्ध प्रवृत्तोऽपि श्लेषः व्यतिरेक विवक्षया त्यज्यमानः रसविशेषं पुष्णाति। न अत्र अलङ्कारद्वयसन्निपातः। किं तर्हि अलङ्कारान्तरमेव श्लेषव्यतिरेकलक्षणं नरसिंहवत् इति चेत् न तस्य प्रकारान्तरेण व्यवस्थापनात्। यत्र हि श्लेषविषय एव शब्दे
प्रकारान्तरेण व्यतिरेकप्रतीतिर्जायते स तस्य विषयः। यथा सहरिर्नाम्ना देवः सहरिर्वरतरग्निवहेन इत्यादौ। अत्र हि अन्येव शब्दश्लेषस्य विषयः अन्यश्च व्यतिरेकस्य। यदि च एवं विधे विषये अलङ्कारान्तरत्वकल्पना क्रियते तत् संसृष्टेर्विषयापहार एव स्यात्। श्लेषमुखेनैवात्र व्यतिरेकस्यात्मलाभः इति न्यायं संसृष्टेर्विषय इति चेत् न व्यतिरेकस्य प्रकारान्तरेणापि दर्शनात्। यथा न कल्पापायवायोः अदय रयदलक्ष्माधरस्यापि शम्या गाढोद्गीर्णोज्ज्वलश्रीः अहनि नरहिता नो तमः कज्जलेन प्राप्तोत्पत्तिः पतङ्गात् न पुनरुपगतामोषम् उष्णत्विषोभो वर्तिः सैव अन्यरूपा सुखयतो निखिलद्वीपदीपस्य दीप्तिः। अत्र हि साम्यप्रपञ्च प्रतिपादनं विनैव व्यतिरेको दर्शितः। नात्र श्लेषमात्राच्चारुत्वप्रतीतिरस्तीति श्लेषस्य व्यतिरेकाङ्गत्वेनैव विवक्षितत्वात् न स्वतः अलङ्कारता इत्यपि न वाच्य। यतः एवं विधे विषये साम्यमात्रादपि प्रतिपादितात् चारुत्वं दृश्यते एव। यथा अकृन्दास्तनितैः विलोचनजलानि अश्रान्तधाराम्बुभिः तद्विच्छेदभुवश्च शोकशिखिनः तुल्यास्तडिद्विभ्रमैः अन्तर्मे दयिता मुखं तव शशि वृत्तिः समैवावयोः तत्किं मामनिशं सखे जलधर त्वं दग्धुमेवोद्यतः इत्यादौ। रसनिर्वहण ऐकतान हृदयः यं च अत्यन्तं निर्वोढुमिच्छति। यथा कोपत्कोमललोलबाहुलतिका पाशेन बद्ध्वा दृढं नीत्वा वासनिकेतनं भजतया सायं सखीनां पुरः भुजो नैवमिति स्खलत् कलगिरा संसूच्य दुश्चेष्टितं धन्यो हन्यत एव निह्नुति परः प्रेयान् हृदत्याः सन्। अत्र हि रूपकम् आक्षिप्तम् अनुर्व्यूढं च परं रसपुष्टगे निर्वोढुमिष्टमपि यं यत्नात् अंगत्वेन प्रत्यवेक्ष्यते यथा श्यामस्वंगं चकितहरिणी प्रेक्षणे दृष्टिपातं गण्डच्छायां शशिनि शिखिनाम्बरभारेषु केशान् उत्पश्यामि प्रतनुषु नदीबीचिषु भ्रूविलासान् हन्त एकस्थं क्वचिदपि न ते भीरु सादृश्यमस्ति श्यामासु अंगं चकितहरिणी प्रेक्षणे दृष्टिपातं गण्डच्छायां शशिनि शिखिनाम्बरभारेषु केशान् उत्पश्यामि प्रतनुषु नदीवीचिषु भ्रूविलासान् हन्त एकस्थं क्वचिदपि न ते चण्डी सादृश्यमस्ति इत्यादौ। स एवम् उपनिबध्यमानः अलङ्कारः रसाभिव्यक्तिहेतुकवेर्भवति। उक्तप्रकारातिक्रमे तु नियमेनैव
रसभङ्गहेतुः सम्पद्यते। लक्ष्यं च तथाविधं महाकविप्रबन्धेष्वपि दृश्यते बहुशः। तत्तु सूक्तिसहस्रद्योतितात्मनां महात्मनां दोषोद्घोषणमात्मन एव दूषणं भवति इति न विभज्य दर्शितम्। किन्तु रूपकादेरलङ्कारवर्गस्य येयं व्यञ्जकत्वे रसादिविषये लक्षणदिग्दर्शिता तामनुसरन् स्वयं च अन्यल्लक्षणमुत्प्रेक्षमाणः यदि अलक्ष्यक्रमप्रतिभम् अनन्तरोक्तं येनं ध्वनेरात्मानम् उपनिबध्नाति सुकविः समाहितचेताः तदा तस्य आत्मलाभो भवति महीयान् इति। क्रमेण प्रतिभात्यात्मा योऽस्यानुस्वानसन्निभः शब्दार्थशक्तिमूलत्वात् सोऽपि द्वेधा व्यवस्थितः। अस्य विवक्षितान्यपरवाच्यस्य ध्वनेः संलक्ष्यक्रमव्यङ्ग्यत्वात् अनुरणनप्रख्यो य आत्मा सोऽपि शब्दशक्तिमूलः अर्थशक्तिमूलश्च इति द्विप्रकारः। ननु शब्दशक्त्या यत्र अर्थान्तरं प्रकाशते स यदि ध्वनेः प्रकार इत्युच्यते तत् इदानीं श्लेषस्य विषय एव अपहृतः स्यात्, नापहृतः इत्याह। आक्षिप्त एवालङ्कारः शब्दशक्त्या प्रकाशते यस्मिन् अनुक्तः शब्देन शब्दशक्त्युद्भवो हि सः। यस्मात् अलङ्कारः न वस्तुमात्रं यस्मिन् काव्ये शब्दशक्त्या प्रकाशते स शब्दशक्त्युद्भवो ध्वनिः इत्यस्माकं विवक्षितम्। वस्तुद्वये च शब्दशक्त्या प्रकाशमाने श्लेषः यथा येन ध्वस्तमनोभवेन बलिजित्कायः पुरा स्त्रीकृतः यश्च उद्वृत्तभुजङ्गहारवलयः गङ्गां च योधारयत् यस्याहुः शशिमच्छिरो हर इति स्तुत्यं च नामामराः आयात् सः स्वयं अंधकक्षयकरः त्वां सर्वदा उमाधवः। येन ध्वस्तम् अनः अभवेन बलिजित्कायः पुरा स्त्रीकृतः यश्च उद्वृत्तभुजङ्गः रवलयः अगं गां च यः अधारयत् यस्याहुः शशिमच्छिरोहरः इति स्तुत्यं च नामामराः पायात् सः स्वयं अंधकक्षयकरस्त्वां सर्वदः माधवः। ननु अलङ्कारान्तर प्रतिभायामपि शेषव्यपदेशो भवति इति दर्शितं भट्टोद्भटेन तत् पुनरपि शब्दशक्तिमूलो ध्वनिः निरवकाश इति आशंकया इदमुक्तम् आक्षिप्तः इति। तत् अयमर्थः यत्र शब्दशक्त्या साक्षात् अलङ्कारान्तरं वाच्यं सत्प्रतिभासते स सर्वश्लेषविषयः। यत्र तु शब्दशक्त्या सामर्थ्याक्षिप्तं वाच्यव्यतिरिक्तं व्यङ्ग्यमेव अलङ्कारान्तरं प्रकाशते स ध्वनेरविषयः। शब्दशक्त्या साक्षादलङ्कारान्तरप्रतिभा यथा तस्या विनापि हारेण निसर्गादेव हारिणो जनयामास कस्य विस्मयं न पयोधरौ। अत्र शृङ्गारव्यभिचारी विस्मयाख्यो भावः साक्षात् विरोधालङ्कारश्च प्रतिभासतः इति विरोधच्छायानुग्राहिणः श्लेषस्यायं विषयः न तु
अनुस्वानोपमव्यङ्ग्यस्य ध्वनेः अलक्ष्यक्रमव्यङ्ग्यस्य तु ध्वनेर्वाच्येन श्लेषेण विरोधेन वा व्यञ्जितस्य विषयः एव यथा मम इव श्लाघ्याशेषतनुं सुदर्शनकरः सर्वाङ्गलीलाजितत्रैलोक्यां चरणारविन्दललितेनाक्रान्तलोको हरिः बिभ्राणां मुखं इन्दुरूपमखिलं चन्द्रात्मचक्षुर्दधत् स्थाने यां स्वतमोरपश्यदधिकां सा रुक्मिणी बोवतात् अत्र वाच्यत एव व्यतिरेकच्छायानुग्राही श्लेषः प्रतीयते यथा च भ्रमिम् अरतिम् अलसहृदयतां प्रलयं मूर्छां तमः शरीरसादं मरणं च जलदभुजगजं प्रसह्य कुरुते विषं वियोगिनीनां यथा वा खंडितमानस कांचन पंकज नर्मथित परिमला यस्य अखंडित दान प्रसरा बाहुबलिघा इव गजेन्द्राः अत्र रूपकच्छायानुग्राही श्लेषो वाच्यतयैवावभासते स च आक्षिप्तः अलङ्कारः यत्र पुनः शब्दान्तरेणाभिहितः स्वरूपः तत्र न शब्दशक्तिर्भवानुरणनरूपव्यङ्ग्यध्वनिव्यवहारः तत्र वक्रोक्त्यादि वाच्यालङ्कारव्यवहार एव यथा दृष्ट्या केशव गोपरागहृतया किञ्चिन् न दृष्टं मया तेनैव स्खलितास्मि नाथ पतितां किं नाम नालम्बसे एकस्त्वं विषमेषु खिन्नमनसां सर्वाबलानां गतिः गोप्याः एवं गदितः सलेशम् अवतात् गोष्ठे हरिर्वश्चिरम् दृष्ट्या केशव गोपरागहृतया किंचिन् न दृष्टं मया तेनैव स्खलितास्मि नाथ पतितां किं नाम नालम्बसे एकस्त्वं विषमेषु खिन्नमनसां सर्वाबलानां गतिः गोप्या एवं गदितः सलेशम् अवतात् गोष्ठे हरिर्वश्चिरम् एवं जातीयकः सर्व एव भवतु कामं वाच्यश्लेषस्य विषयः यत्र तु सामर्थ्याक्षिप्तं सत् अलङ्कारान्तरं शब्दशक्त्या प्रकाशते स सर्व एव ध्वनेर्विषयः यथा अत्रान्तरे कुसुमसमययुगमुपसंहरन् जृम्भत ग्रीष्माभिधानः फुल्लमल्लिकाधवलाट्टहासो महाकालः यथा च उन्नतः उल्लसद्धारः काला गुरुमलीमसः पयोधरभरस्तन्व्याः तं न चक्रेऽभिलाषिणम् यथा वा दत्तानन्दाः प्रजानां समुचितसमयाकृष्टसृष्टैः पयोभिः पूर्वाह्ने विप्रकीर्णा दिशि दिशि विरमत्यह्नि संहारभाजः दीप्तंशोः दीर्घदुःखप्रभव भवभयोदन्वदुत्तारणावः गावः वः पावनानां परमपरिमितां प्रीतिमुत्पादयन्तु तत्तानन्दः प्रजानां समुचितसमयाकृष्टसृष्टैः पयोभिः पूर्वाह्ने विप्रकीर्णा दिशि दिशि विरमत्यह्नि संहारभाजः
दीप्तांशर्दीर्घदुःखप्रभव भवभयोदन्वदुत्तारणा भोगावो वः पावनानां परम् अपरिमितां प्रीतिम् उत्पादयन्तु। येषु उदाहरणेषु शब्दशक्त्या प्रकाशमाने सति अप्राकरणिके अर्थान्तरे वाच्यस्य असंबद्धार्थाभिधायित्वं मा प्रसाङ्क्षीत् इति अप्राकरणिक प्राकरणिकार्थयोः उपमानोपमेयभावः कल्पयितव्यः सामर्थ्यात् इति अर्थाक्षिप्तोऽयं श्लेषो न शब्दोपारूढः इति विभिन्न एव श्लेषात् अनुस्वानोपमव्यङ्ग्यस्य ध्वने विषयः। अन्येपि च अलङ्काराः शब्दशक्तिमूल अनुस्वानरूपव्यङ्ग्ये ध्वनौ सम्भवन्ति एव। तथा हि विरोधोऽपि शब्दशक्तिमूलानुस्वानरूपो दृश्यते। यथा स्थाण्वीश्वराख्यजनपदवर्णने भट्टबाणस्य यत्र च मातङ्गगामिन्यः शीलवत्यश्च गौर्यो यत्र च मातङ्गगामिन्यः शीलवत्यश्च गौर्यो विभवरताश्च श्यामा पद्मरागिण्यश्च धवलद्विजशुचिवदना अधिरामोदनिश्वसाश्च प्रमदाः। यत्र च मातङ्गगामिन्यशीलवत्यश्च गौर्यो विभवरताश्च श्यामा पद्मरागिण्यश्च धवलद्विजशुचिवदना अभिरामोदनिश्वसनाश्च प्रमदाः। अत्र हि वाच्यो विरोधः तच्छायानुग्राही वा श्लेषोऽयम् इति न शक्यं वक्तुम्। साक्षाच्छब्देन विरोधालङ्कारस्य अप्रकाशितत्वात्। यत्र हि साक्षाच्छब्दावेदितो विरोधालङ्कारः तत्र हि श्लिष्टोक्तौ वाच्यालङ्कारस्य विरोधस्य श्लेषस्य वा विषयत्वम्। यथा तत्रैव समवाय इव विरोधिनां पदार्थानां तथा हि सन्निहितबालान्धकारापि भास्वन्मूर्तिः इत्यादौ। यथा वा ममैव सर्वैकशरणम् अक्षयम् अधीशमीशं धियां हरिं कृष्णं चतुरात्मानं निष्क्रियं हरिमथनं नमत चक्रधरं सर्वैकशरणमक्षयमधीशमीशं धियां हरिं कृष्णं चतुरात्मानं निष्क्रियं हरिमथनं नमत चक्रधरम्। अत्र हि शब्दशक्तिमूलानुस्वानरूपो विरोध स्फुटमेव प्रतीयते। एवं विधो व्यतिरेकोऽपि दृश्यते। यथा ममैव खं ये अत्युज्ज्वलयन्ति लूनतमसः एव नखोद्भासिनः ये पुष्णन्ति सरोरुह श्रियमपि क्षिप्ताब्जभासश्च ये मूर्धस्वभासिनः क्षितिभृतां ये चामराणां शिरांसि आक्रामन्त्युभयेऽपि ते दिनपतेः पदाश्रिये सन्तु वः। एवम् अन्येऽपि शब्दशक्तिमूलानुस्वानरूपव्यङ्ग्यध्वनिप्रकाराः सन्ति। ते सहृदयैः स्वयम् अनुसर्तव्याः। इह तु ग्रन्थविस्तरभयात् न तत्प्रपञ्चः कृतः। अर्थशक्त्युद्भवस्त्वन्यो यत्रार्थः सप्रकाशते यस्तात्पर्येण वस्त्वन्यद्व्यनक्तिं विना स्वतः यस्तात्पर्येण वस्त्वन्यद् व्यनक्त्युक्तिं विना स्वतः। यत्र अर्थः स्वसामर्थ्यात् अर्थान्तरम् अभिव्यनक्ति शब्दव्यापारं विनैव सः अर्थशक्त्युद्भवो नाम अनुस्वानोपमव्यङ्ग्यो ध्वनिः। यथा एवं वादिनिदेव ऋषौ पार्श्वे पितुरधोमुखी लीलाकमलपत्राणि गणयामास केवलम्। अत्र हि लीलाकमलपत्रगणनम् उपसर्जनीकृतस्वरूपं शब्दव्यापारं विनैव अर्थान्तरं व्यभिचारिभावलक्षणं प्रकाशयति। न चायम्
अलक्ष्यक्रमव्यङ्ग्यस्यैव ध्वनेर्विषयः यतः यत्र साक्षाच्छब्दनिवेदितेभ्यः विभावानुभावव्यभिचारिभ्यः रसादीनां प्रीतिः सः तस्य केवलस्य माध्यमः यथा कुमारसंभवे मधुप्रसंगे वसन्तपुष्पाभरणं वहन्त्या देव्याः आगमनादिवर्णनं मनोभवशरसन्धानपर्यन्तं शम्भोश्च परिवर्तधैर्यस्य चेष्टाविशेषवर्णनादि साक्षाच्छब्दनिवेदितम् इह तु सामर्थ्याक्षिप्तव्यभिचारिमुखेन रसप्रतीतिः तस्मात् अयम् अन्यो ध्वनेः प्रकारः यत्र च शब्दव्यापारसहायः अर्थान्तरस्य व्यञ्जकत्वेन उपादीयते स नास्यध्वनेर्विषयः यथा संकेतकालमनसंवितं ज्ञात्वा विदग्धया हसन्नेत्रार्पिताकूटं लीलापद्मं निमीलितम् अत्र लीलाकमलनिमीलनस्य व्यञ्जकत्वम् उक्त्यैव निवेदितम् अत्र लीलाकमलनिमीलनस्य व्यञ्जकत्वम् उक्त्यैव निवेदितम् तथा च शब्दार्थशक्त्या क्षिप्तोऽपि व्यङ्ग्योऽर्थः कविना पुनः यत्र आविष्क्रियते स्वोक्त्या सान्यैवालङ्कृतिर्ध्वनेः शब्दशक्त्या अर्थशक्त्या शब्दार्थशक्त्या वा आक्षिप्तोऽपि व्यङ्ग्योऽर्थः कविना पुनः यत्र स्वोक्त्या प्रकाशीक्रियते सः अस्मात् अनुस्वानोपमव्यङ्ग्याध्वनेः अन्य एव अलङ्कारः अलक्ष्यक्रमव्यङ्ग्यस्य वा ध्वनेः सति संभवे स तादृक् अन्योऽलङ्कारः तत्र शब्दशक्त्या यथा वत्से मागाविषादं श्वसनमुरुजवं सन्त्यज ऊर्ध्वप्रवृत्तं कम्पः को वा गुरुस्ते भवतु बलभिदादिभितेन अत्र याहि प्रत्याख्यानं सुराणानीति भयशमनच्छद्मना कारयित्वा यस्मै लक्ष्मीमदात् वः सदहतु दुरितं मंथमूढां पयोधिः अर्थशक्त्या यथा अम्बा शेतेऽत्र वृद्धा परिणतवयसामग्रणीः अत्र तातः निशेषागारकर्मश्रमशिथिलतनुः कुम्भदासी तथात्र अस्मिन् पाप अहमेका कतिपय दिवस प्रोषित प्राणनाथ पान्थय इत्थं तरुण्या कथितम् अवसर व्याहृति व्याजपूर्वम् उभयशक्त्या यथा दृष्ट्या केशव गोपरागहर्तया इत्यादौ प्रौढोक्तिमात्र निष्पन्न शरीरः संभवी स्वतः अर्थोऽपि द्विविधो ज्ञेयो वस्तुनोऽन्यस्य दीपकः अर्थशक्त्युद्भवानुरणनरूपव्यङ्ग्ये ध्वनौ यो व्यञ्जकोऽर्थोक्तः तस्यापि द्वौ प्रकारौ अर्थशक्तिद्भव अनुरणनरूपव्यङ्ग्ये ध्वनौ यो व्यञ्जकोऽर्थोक्तः तस्यापि द्वौ प्रकारौ कवेः कविनिबद्धस्य वा वक्तुः प्रौढोक्तिमात्रनिष्पन्नशरीरः एकः स्वतः सम्भवी च द्वितीयः कविप्रौढोक्तिमात्रनिष्पन्नशरीरो यथा सज्जेहि सुरहिमासो नदाव अप्पेयि जुवै जन लक्षमुहे अहिण सहारमुहे नवपल्लव पत्तळे अनङ्गस्व सरे सज्जयति सुरभिमासो न तावदर्पयति युवतिजनलक्ष्यमुखान् अभिनव सहकारमुखान् नवपल्लवपत्रलान् अनङ्गस्य शरान् कविनिबद्धवक्तृप्रौढोक्तिमात्रनिष्पन्नशरीरो यथा उदाहृतमेव शिखरिणीत्यादि यथा वा सागर वीण्णजौवनहस्तालम्बं समुन्नमन्तेहिं
अभ्युत्थानं दिय ममहस्य भिन्नं तुह ठणेहिम्। स्वतः संभवी यः औचित्येन बहिरपि संभाव्यमान सद्भावः न केवलं भनितिवशेनैव अभिनिष्पन्न शरीरः। सादर वितीर्ण यौवन हस्तावलंबं समुन्नमध्याम् अभ्युत्थानमिव मन्मथस्य दत्तं तवस्तनाभ्याम्। स्वतः संभवी यः औचित्येन बहिरपि संभाव्यमान सद्भावः न केवलं भनितिवशेनैव अभिनिष्पन्न शरीरः। यथा उदाहृतम् एवं वादिनी इत्यादि। यथा वा सिहिबिंझ कण्णऊरा या बाहस्य गव्विरीभमै मुक्ताफल गय्य पसाहणाणमु मध्ये सवत्तीर्णं शिखिबिंझ कर्णबूरा जाया व्याधस्य गर्भिणी भ्रमति मुक्ताफल रचित प्रसाधनानां मध्ये सपत्नीनाम्। अर्थशक्तेरलङ्कारो यत्राप्यन्यः प्रतीयते अनुस्वानोपमं व्यङ्ग्यः सप्रकारोपरो ध्वनिः। वाच्यालंकार व्यतिरिक्तो यत्र अन्यः अलंकारः अर्थसामर्थ्यात् प्रतीयमानः अवभासते सः अर्थशक्तिद्भवो नाम अनुस्वानरूपव्यङ्ग्यो अन्यो ध्वनिः। तस्य प्रविरल विषयत्वमाशंक्य इदमुच्यते। रूपकादिरलंकार वर्गो यो वाच्यतां श्रितः स सर्वो गम्यमानत्वं बिभ्रत् भूम्ना प्रदर्शितः। अन्यत्र वाच्यत्वेन प्रसिद्धो यो रूपकादिरलंकारः सः अन्यत्र प्रतीयमानतया बाहुल्येन प्रदर्शितः तत्र भवद्भिः भट्टोद्भटादिभिः। तथा च ससंदेहादिषु उपमारूपकातिशयोक्तीनां प्रकाशमानत्वं प्रदर्शितम् इति अलङ्कारान्तरस्य अलङ्कारान्तरे व्यङ्ग्यत्वं न यत्नप्रतिपाद्यम्। यत् पुनः उच्यते एव अलङ्कारान्तरस्यापि प्रतीतौ यत्र भासते तत्परत्वं न वाच्यस्य नासौ मार्गो ध्वनेर्मतः। अलङ्कारान्तरेषु तु अनुरणन रूपालंकार प्रतीतौ सत्यामपि यत्र वाच्यस्य व्यङ्ग्य प्रतिपादन औन्मुख्येन चारुत्वं न प्रकाशते नासौ ध्वनेर्मार्गः। तथा च दीपकादौ अलंकारे उपमायाः गम्यमानत्वे अपि तत्परत्वेन चारुत्वस्य अव्यवस्थानात् न ध्वनिव्यपदेशः। यथा चंदमू ये हिंसा नलिनी कमले कुसुमगुच्छे हंसे सरसोह कौवकः सज्जने करैगरी चंद्रमयूखैर्निशा नलिनी कमलैः कुसुमगुच्छैर्लता हंसैः शारदशोभा काव्यकथा सज्जनैः क्रियते कुर्वी इत्यादिषु उपमागर्भत्वेपि सति वाच्यालंकारमुखेनैव चारुत्वं व्यपतिष्ठते न व्यङ्ग्यालंकारतात्पर्येण। तस्मात् तत्र वाच्यालंकारमुखेनैव काव्यव्यपदेशः ज्ञाय्यः। यत्र तु व्यङ्ग्यपरत्वेनैव वाच्यस्य व्यवस्थानं तत्र व्यङ्ग्यमुखेनैव व्यपदेशो युक्तः। यथा प्राप्तश्रीरेष कस्मात् पुनरपि मयितं मन्थखेदं विदध्यात् निद्रामप्यस्य पूर्वामनलसमनसो नैव संभावयामि सेतुं बध्नाति भूयः किम् इति च सकलद्वीपनाथानुजातस्त्वय्यायाते वितर्कानिति दधत इव भाति कंपः पयोधेः। यथा वा ममैव लावण्यकान्तिपरिपूरितदिङ्मुखेऽस्मिन् स्मेरे धुना तव मुखे तरलायताक्षी
क्षोभं यदेति न मनागपिते न मन्ये सुव्यक्तमेव जलराशिरयं पयोधिः इत्येवं विधे विषये अनुरणन रूपरूपकाश्रयेण काव्यचारुत्वव्यवस्थानात् रूपकध्वनिरिति व्यपदेशो न्याय्यः उपमाध्वनिर्यथा वीराणां रमते घुसृणारुणे न तथा प्रियास्तनोच्छन्दे दृष्टि रिपु गज कुंभस्थले यथा बहल सिंदूरे वीराणां रमयि घुसृणरुणमि न तदा प्रियाथनु छन्दे दृष्टि रियुग कुंभस्थलमि जह बहल सिंदूरे वीराणां रमते घुसुर्ण अरुणे न तथा प्रियास्तनोत्संगे दृष्टि रिपु गज कुंभस्थले यथा बहल सिंदूरे यथा वा ममैव विषमबाणलीलायाम् असुरपराक्रमणे कामदेवस्य तं तान सिरिसहोरहरणं कियाम् एकरसं बिम्बाहरे पियाणं निवेशयं कुसुमबाणेन तत्तेषां श्रीसहोदररत्नाहरणे हृदयमेकरसं बिम्बाधरे प्रियाणां निवेशितं कुसुमबाणेन आक्षेपध्वनिर्यथा सवक्तुमखिलान् शक्तो हयग्रीवाश्रितान् गुणान् योऽम्बुकुम्भैः परिच्छेदं ज्ञातुं शक्तो महोदधेः अत्र अतिशयोक्त्या हयग्रीवगुणानाम् अवर्णनीयता प्रतिपादनरूपस्य असाधारण तद्विशेषप्रकाशनपरस्य आक्षेपस्य प्रकाशनम् अर्थान्तरन्यासध्वनिः शब्दशक्तिमूलानुरणनरूपव्यङ्ग्यः अर्थशक्तिमूलानुरणनरूपव्यङ्ग्यश्च सम्भवति तत्र आद्यस्य उदाहरणम् दैवायत्ते फले किं क्रियताम् एतावत् पुनर्भणामः रक्ताशोकपल्लवाः पल्लवानामन्येषां न सदृशाः रक्ताशोकपल्लवाः पल्लवानामन्येषां न सदृशाः पदप्रकाशश्चायं ध्वनिरिति वाक्यस्य अर्थान्तरतात्पर्येऽपि सति न विरोधः द्वितीयस्य उदाहरणं यथा हृदयस्थापितमन्युम् अपरोषमुखीमपि मां प्रसादयन् अपराधस्यापि न खलु ते बहुज्ञा रोषितुं शक्यम् अत्र हि वाच्यविशेषेण सापराधस्यापि बहुज्ञस्य कोपः कर्तुमशक्यः इति समर्थकं सामान्यम् अन्वितम् अन्यत् तात्पर्येण प्रकाशते व्यतिरेकध्वनिः अपि उभयरूपः सम्भवति तत्र आद्यस्य उदाहरणं प्राक् प्रदर्शितमेव द्वितीयस्य उदाहरणं यथा यायेयवनोद्देशे कुब्जयेव पादपो गलितपत्रः मानुषे लोके त्यागैकरसो दरिद्रश्च अत्र हि त्यागैकरसस्य दरिद्रस्य जन्म अनभिनन्दनं त्रुटितपत्रकुब्जपादप जन्माभिनन्दनं च साक्षात् शब्दवाच्यं तथा विधादपि पादपात् तादृशस्य वंशः उपमानोपमेयत्व प्रतीतिपूर्वकं शौच्यतायाम् आधिक्यं तात्पर्येण प्रकाशयति तथा विधादपि पादपात् तादृशस्य वंशः उपमानोपमेयत्व प्रतीतिपूर्वकं शौच्यतायाम् आधिक्यं तात्पर्येण प्रकाशयति उत्प्रेक्षाध्वनिर्यथा चन्दनासक्तभुजगनिःश्वासानिलमूर्च्छितः मूर्च्छजत्येष पथिकान् मधौ मलयमारुतः अत्र हि मधौ मलयमारुतस्य पथिकमूर्च्छाकारित्वं मन्मथोन्माथ दायित्वेन एव तत्तु चन्दनासक्तभुजगनिःश्वासानिलमूर्च्छितत्वेन उत्प्रेक्षितमिति
प्रेक्षा साक्षादनुक्तापि वाक्यार्थ सामर्थ्यात् अनुरणन रूपा लक्ष्यते न च एवं विधे विषये विवादि शब्द प्रयोगमन्तरेण असंबद्धतैव इति शक्यते वक्तुम् गमकत्वात् अन्यत्रापि तदप्रयोगे तदर्थावगति दर्शनात् यथा ईर्ष्याकलुषस्यापि तव मुखस्य नन्वेष पूर्णिमा चन्द्रः अद्य सदृशत्वं प्राप्य अंग एव नमाति यथा वा त्रासाकुलः परिपतन् परितो निकेतान् कुम्भिर्न कैश्चिदपि धन्विभिरन्वबन्धी तस्थौ तथापि न मृगः क्वचिदङ्गनाभिर्कर्णपूर्णनयनेषु हते क्षणश्रीः तस्थौ तथापि न मृगः क्वचिदङ्गनाभिर्कर्णपूर्णनयनेषु हते क्षणश्रीः शब्दार्थ व्यवहारे च प्रसिद्धिरेव प्रमाणम् श्लेषध्वनिर्यथा यम्या इति प्राप्तवतीः पताकाः रागं विविक्ता इति वर्थयन्ति यस्यामसेवन्तनमद्वलीकाः समं वधूभिर्बलभिर्युवानः अत्र वधूभिः सह बलभिः असेवन्ता इति वाक्यार्थप्रतीतेः अनन्तरं बद्ध्व इव बलभ्यः इति श्लेषप्रतीतिः आशब्दापि अर्थसामर्थ्यात् मुख्यत्वेन वर्तते यथासंख्यध्वनिर्यथा अंकुरितः पल्लवितः कोटकितः पुष्पितश्च सहकारः अंकुरितः पल्लवितः कोटकितः पुष्पितश्च हृदिमदनः अत्र हि यथोद्देशमनोद्देशे यच्चारुत्वम् अनुरणनरूपं मदनविशेषणभूत अंकुरितादि शब्दगतं तन्मदन सहकारयोः तुल्ययोगिता समुच्चय लक्षणात् वाच्यात् अतिरिच्यमानमालक्ष्यते एवं अन्येऽपि अलङ्काराः यथा योगं योजनीयाः एवं अलङ्कारध्वनिमार्गं व्युत्पाद्य तस्य प्रयोजनवत्तां स्थापयितुम् इदमुच्यते शरीरीकरणं येषां वाच्यत्वे न व्यवस्थितं ते लङ्काराः परां छायां यान्ति ध्वन्यङ्गतां गताः ध्वन्यङ्गता च उभाभ्यां प्रकाराभ्यां व्यञ्जकत्वेन व्यङ्ग्यत्वेन च तत्र इह प्रकरणात् व्यङ्ग्यत्वेन इति अवगन्तव्यम् व्यङ्ग्यत्वेऽपि अलङ्काराणां प्राधान्यविवक्षायामेव सत्यां धनावन्तः पातः इतरथा तु गुणीभूतव्यङ्ग्यत्वं प्रतिपादयिष्यते अंगित्वेन व्यङ्ग्यतायामपि अलङ्काराणां द्वयी गतिः कदाचित् वस्तुमात्रेण व्यज्यन्ते कदाचित् अलङ्कारेण तत्र यज्यन्ते वस्तुमात्रेण यदालङ्कृतयस्तदा ध्रुवं ध्वन्यङ्गता तासां काव्यवृत्तिस्तदाश्रया यस्मात् तत्र तथाविधव्यङ्ग्यालङ्कारपरत्वेन एव काव्यं प्रवृत्तम् अन्यथा तु तत् वाक्यमात्रमेव स्यात् तासामेव अलङ्कृतीनाम् अलङ्कारान्तरव्यङ्ग्य भावे ध्वन्यङ्गता भवेत् चारुत्वोत्कर्षतो व्यङ्ग्यप्राधान्यं यदि लक्ष्यते उक्तं ह्येतत् चारुत्वोत्कर्षनिबन्धनावाच्यव्यङ्ग्ययोः प्राधान्यविवक्षा इति वस्तुमात्रव्यङ्ग्यत्वे च अलङ्काराणाम् अनन्तरोपदर्शितेभ्यः एव उदाहरणेभ्यः विषयः अन्येयः तदेवम् अर्थमात्रेण अलङ्कारविशेषरूपेण वाक्येन अर्थान्तरस्य अलङ्कारस्य वा प्रकाशने चारुत्वोत्कर्षनिबन्धने सति प्राधान्ये अर्थशक्तिद्भवानन अनुरणनरूप व्यङ्ग्यो निरवगन्तव्यः व्यङ्ग्यो ध्वनिरवगन्तव्यः अर्थशक्तिद्भवानुरणनरूपो व्यङ्ग्यो ध्वनिरवगन्तव्यः एवं ध्वनेः प्रभेदान् प्रतिपाद्य
तदाभासविवेकं कर्तुमिदमुच्यते। यत्र प्रतीयमानोऽर्थः प्रम्लिष्टत्वेन भासते वाच्यस्य अङ्गतया वापि नास्यासौ गोचरोध्वनेः। द्विविधोऽपि प्रतीयमानस्फुटः स्फुटस्तात् तत्र एव स्फुटः शब्दशक्त्या अर्थशक्त्या वा प्रकाशते स एव ध्वनेर्मार्गः नेतरः। स्फुटोऽपि यः अभिधेयस्य अङ्गत्वेन प्रतीयमानः अवभासते सः अस्य अनुरणनरूपव्यङ्ग्यस्य ध्वनेः अगोचरः। यथा कमलाकरा न मलिता हंसा उड्डायिता न च सहसा तेनापि ग्रामतडागे अभ्रमुक्तानितं क्षिप्रम्। अत्र हि प्रतीयमानस्य मुग्धवध्वाः जलधरप्रतिबिम्बदर्शनस्य अचाङ्गत्वमेव। एवं विधे विषये अन्यत्रापि यत्र व्यङ्ग्यापेक्षया वाच्यस्य दारुत्वोत्कर्षप्रतीत्या प्राधान्यमवसीयते तत्र व्यङ्ग्यस्य अङ्गत्वेन प्रतीतेः ध्वनेः अविषयत्वम्। एवं विधे विषये अन्यत्रापि यत्र व्यङ्ग्यापेक्षया वाच्यस्य दारुत्वोत्कर्षप्रतीत्या प्राधान्यमवसीयते तत्र व्यङ्ग्यस्य अङ्गत्वेन प्रतीतेः ध्वनेः अविषयत्वम्। यथा वेतसलता गहनोड्डीनसगुणिकोलाहलं शृण्वत्याः गृहकर्मव्यापृता यावद्वा सीदन्त्यङ्गानि। एवं विधो विषयः प्रायेण गुणीभूतव्यङ्ग्यस्य उदाहरणत्वेन निर्देक्ष्यते। यत्र तु प्रकरणादिप्रतिपत्त्या निर्धारितविशेषः वाच्यः अर्थः पुनः प्रतीयमानाङ्गत्वेनैव अवभासते सोऽस्यैव अनुरणनरूपव्यङ्ग्यस्य ध्वनेः मार्गः। यथा उच्चिनु पतितं कुसुमं माधुनीः शेफालिकां फालिकस्नुषे एष ते विषमविपाकः श्वशुरे न श्रुतो वलयशब्दः। अत्र हि अविनयवतिना सह रममाणा सखी बहिश्रुतवलय कलकलया सख्या प्रतिबोध्यते। एतदपेक्षणीयं वाच्यार्थप्रतिपत्तये। प्रतिपन्ने च वाच्ये अर्थे तस्य अविनयप्रच्छादनतात्पर्येण अभिधीयमानत्वात् पुनः व्यङ्ग्याङ्गत्वमेव इति अस्मिन् अनुरणनरूपव्यङ्ग्यध्वनौ अन्तर्भावः। एवं विवक्षितवाच्यस्य ध्वनेः तदाभासविवेके प्रस्तुते सति अविवक्षितवाच्यस्यापि तं कर्तुम् आह। अव्युत्पत्तेरशक्तेर्वा निबन्धो यस्खलद्यतेः शब्दस्य सचनज्ञेयः सूरिभिर्विषयो ध्वनेः। स्खलद्यतेः उपजगतस्य शब्दस्य अव्युत्पत्तेः अशक्तेर्वा निबन्धः यः सः च न ध्वनेर्विषयः। यतः सर्वेष्वेव प्रभेदेषु स्फुटत्वेनावभासनं यत् व्यङ्ग्यस्य अङ्गीभूतस्य तत्पूर्णं ध्वनिलक्षणम् तच्च उदाहृतविषयमेव इति श्रीराजानक आनंदवर्धन आचार्य विरचिते ध्वन्यालोके द्वितीय उद्योतः प्राज्यं प्रोल्लासमत्रं सद्भेदेनासूच्यते यया वन्दे अभिनवगुप्तोऽहं पश्यन्ति तामिदं जगत्।